ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अध वादिराजयतिविरचितं हयग्रीवसम्पदास्तोत्रम्। हयग्रीव हयग्रीव हयग्रीवेति वादिनं नरं मुञ्चन्ति पापानि दरिद्रमिव योषितः। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्याप्रवाहवात्। हयग्रीव हयग्रीव हयग्रीवेति यो ध्वनिः विशोभते स वैकुण्ठ कवाटोद्घाटनक्षमः। श्लोकत्रयमिदं पुण्यं हयग्रीवपदाङ्कितं वादिराजयति प्रोक्तं पठतां सम्पदां पदम् इति श्रीमद्वादिराजपूज्यचरणविरचित हयग्रीवसम्पदास्तोत्रं सम्पूर्णम्।